ओम प्रणम्य शीर्षा देवं घोरीपुत्रं विनायकं भगतवाश ईश्वरेण नित्यमायुष्वकामार्थसिद्धय प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकां तृतीयं क्रस्थपिङ्गाक्षं गजवस्तं चतुर्थकां लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं वेगनराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादश गणपतिं च द्वादशं तुं गजाननं द्वादशेतानि नामानि त्रिसन्ध्याय न च वेदनभयं तस्य सर्वसिद्धे करं परं विद्यारथे लभते विद्याधनार्थे लभते धनं तारथे लभते पुत्रान् मोक्षारथे लभते गतिं जपेत गणपतेः स्तोत्रं षड्भिर्मासे बलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशयः कास्तेभ्यो ब्राह्मणेभ्यः स्वलिखितभाय समर्पेत् तस्य विद्या भवेत् सर्वगणतस्य प्रसादतः ॐ धूपमदीपं दर्शयामि धूरसे धुरवधुरवन्तं जनमात देववनहितं मा चन्द्रमा मनसुजात चक्षुर्जो अजायत स्तोत्राद्राजो च प्राणश्च मोहकः गणेरजायतः ॐ श्रीगजाननाय नमः गं गणपतिर्देवताय नमः।